कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कंकणं सर्वांगे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूड़ा मणिः फुल्लेन्दी वरकान्ति मिन्दुवदनं वरहावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोपसङ्घावृतं गोविन्दं कळवेणुवादनपरं दिव्याङ्गभूषं भजे। कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालप्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहूर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरी प्रियकारकः कमलामुखलोलाख्यः पुण्डरीक स्वभावः दूर्वासा कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः काळिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नन्दादि गोकुलत्राता दाता दारिद्र्य भञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागर सिन्धुजः गजगामी गजोद्धारी कामी कामकळनिधिः कळङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलाश्वरभूषणः रामो नीलाम्बरो देवो हळिदुर्मदमर्दनः सहस्राक्ष पुरीभेत्ता महामारी विनाशनः शिवः शिवतमो वेत्ता
पूजकः कुमारी वरदायी च वरेण्यो मिनकेतनः नरो नारायणो धीरो राधापति रुदारधीः श्रीपति श्रीनिधिः श्रीमान् मापति प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवती रमणो राम चञ्चलाश्चरुलोचनः रामायण शरीरोऽयं